नमस्कार मित्राणि, शुभ संध्या। कॉन्ट्राक्ट हाई स्कूल विंशति द्वाविंशति वर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते अद्य वयम् एकस्य नूतन प्राक्टीस् सेट् आनीतवन्तः। इदानीं तेषां प्रश्नानाम् एव सम्प्रति विश्लेषणं कुर्मः, चर्चां कुर्मः। प्रत्येकप्रश्नस्य समीचीनम् उत्तरं किं जानीमः, पुनश्च किमर्थं तदेव उत्तरं सम्यक् तस्मिन् विषये अपि चर्चामेव कुर्मः एव। आसीत् एव इदानीमपि तद् प्राक्टीस् सेट् उपलब्धः अस्ति। डिस्क्रिप्शन मध्ये लिंक अस्ति, तत्र गत्वा भवन्तः भागं ग्रहीतुम् अर्हन्ति। पुनश्च कमेंट बॉक्स मध्ये अपि अहं पिन् कृतवान् प्राक्टीस् सेट् इत्यस्य लिंक, तत्रापि गत्वा भवन्तः भागं ग्रहीतुम् अर्हन्ति। प्रारम्भं कुर्मः। विषयाः सन्ति संस्कृतभाषा मनोविज्ञानं, पुनश्च संस्कृतशिक्षादानपद्धति। सम्पर्कात् एव प्रश्नाः सन्ति। प्रथमप्रश्नः अस्ति, पश्यन्तु। संविधानस्य 343(2) अनुच्छेदानुसारं हिंदी राजकीय भाषा अस्ति, हिंदी सहायक राजकीय भाषा अस्ति, आंग्ल भाषा राजकीय अस्ति, आंग्ल भाषा सहायक राजकीय भाषा अस्ति। अवगच्छन्तु एकः विषयः एव। 343 तः 351 पर्यन्तं 343 तः 351 पर्यन्तम् अस्माकं देशस्य राजकीय भाषा विषये एव उल्लिखितः अस्ति एव। अत्र प्रश्नः अस्ति 343(2) मध्ये किम् उल्लिखितः अस्ति। 343(2) मध्ये उल्लिखितः अस्ति आंग्ल भाषा सहायक राजकीय भाषा अस्ति इति। संविधान सभाया यदा तत्र चर्चां भवति तस्मिन् समये सर्वे चिन्तितवन्तः संस्कृतं राष्ट्रभाषा भवतु, हिंदी राष्ट्रभाषा भवतु। नैकेषु स्थानेषु एतस्य विरोधम् अभवत्। अतः अन्तिमे सर्वे निष्पत्तिं नीतवन्तः यत् हिंदी अस्माकं राजकीय भाषा भवेत्, पुनश्च देवनागरी अपि अस्माकं देवनागरी लिपि अपि राष्ट्रीय लिपि अथवा राजकीय लिपि भवतु इति सर्वे प्रस्तावं दत्तवन्तः। एतदासीत् 343(1) मध्ये। 343(2) मध्ये किं निष्पत्ति नीतवन्तः, आंग्लभाषा तत्र सहायिका भाषा भवेत्। 343(2) मध्ये कुत्रचित् ख इति अपि लिखितं भवति, आंग्लभाषा सहायिका राजभाषा भवेत्। तदपि तत्र समय अपि निर्धारितः आसीत्, समय तत्र उल्लिखितः आसीत् 1965 पर्यन्तं। ते उक्तवन्तः यत् 1965 वर्षपर्यन्तं केवलं आंग्लभाषा अस्माकं सहायिक राजभाषा रूपेण भवतु। कुत्र कुत्र प्रयोगः पुनश्च भविष्यति, कार्यकारी क्षेत्रेषु इत्युक्ते ऑफिशियल कार्येषु, न्यायिक इत्युक्ते न्यायालयेषु इत्यादि स्थानेषु एव आंग्लभाषा व्यवहार्य नाम सहायिक राजभाषा रूपेण व्यवहारं भविष्यति। किन्तु 1963 तमे वर्षे एव पुनश्च अत्रापि सामान्य रूपेण परिवर्तनं कृत्वा इदानीं पर्यन्तम् अस्माकम् आंग्लभाषा सहायिक राजभाषा रूपेण प्रचलति। अतः 343(2) अनुगुणम् अनुच्छेदानुसारम् आंग्लभाषा सहायिक राजभाषा अस्ति, 343(1) अनुसारं हिंदी राजकीय भाषा अस्ति। परवर्ती प्रश्नं पश्यन्तु। अत्र कदाचित् क्रमः अत्र तत्र अस्ति। सम्प्रति 21तमः प्रश्नः अस्ति, वर्गप्रहेलिका क्रॉसवर्ड क्रीडा वर्धयति। एतत् अवगच्छन्तु एकवारं। वर्गप्रहेलिका क्रॉसवर्ड इत्युक्ते किम्, एतादृशी क्रीडा भाषाक्षेत्रे कुत्र प्रचलति, एतत् प्रारम्भिकसमये अस्माकं ज्ञातव्यम्। एषा क्रीडा कीदृशी अस्ति अपि ज्ञातव्यः। वर्गप्रहेलिका छात्राणां किं वर्धयति, श्रवणकौशलं, लेखनकौशलं, शब्दज्ञानं, साहित्यिकार्थं। क्रॉसवर्ड क्रीडा अथवा वर्गप्रहेलिका का क्रीडा अस्ति एकवारं पश्यन्तु। एषा अस्ति एव वर्गप्रहेलिका अथवा क्रॉसवर्ड। एवं एकप्रकारेण बन्धनी मध्ये अथवा प्रकोष्ठे बहवः अक्षराणि भवन्ति, बहूनि अक्षराणि भवन्ति। तेषाम् एव तत्र किं करणीयम्, एकमेकं शब्दं करणीयं। प्रायः बाल्यकाले वयम् एतादृशा क्रीडा क्रीडितवन्तः। यथा पश्यन्तु, एकः वर्णः अत्र अस्ति, वदति, एकः शब्दः अत्र भवति, क्रियापदं भवति। पुनश्च इतोपि अत्र भवति, बसति इति एकः पदं भवति। एवं प्रकारेण वहति, एवं प्रकारेण छात्राणां कस्य कौशलस्य, कस्य ज्ञानस्य वर्धनं वयं कुर्मः। वदामः चेत् एतत् छात्रः करोति चेत् तस्य श्रवणकौशलस्य वृद्धिः न भवति, अतः सम्यक् उत्तरं भवति। लेखनकौशलस्य अपि वृद्धिः न भवति, अतः सम्यक् उत्तरं भवति शब्दज्ञानं। सः अधिकाधिकशब्दान् ततः सः अन्वेषणं करोति, अधिकाधिकशब्दान् अपि सः अन्वेषणं कृत्वा अपि वदति, लिखति, अतः तस्य मुख्यं भवति शब्दज्ञानवर्धनं भवति। एतादृशी क्रीडा अपि अहं मम विद्यालये अपि यत्र पाठ्यं तत्रापि कृतवान्। छात्राः आनन्दं क्रीडन्ति, सर्वे स्वोच्छामपि क्रीडन्ति। अतः अस्माकम् एतादृशा क्रीडाः अपि यदा वयं विद्यालयेषु उद्योगं प्राप्नुमः तस्मिन् काले करणीयमेव। परवर्ती प्रश्नं पश्यन्तु। 25 क्रमः अस्ति एव प्रश्नस्य।
भाषायाः अक्षरध्वनिसम्बन्धस्थापनद्वारा पठनस्य अध्यापनम् अस्ति। पाठयामः, विषयं वयं पाठयामः। भाषायाः ध्वनिसम्बन्धस्थापनद्वारा अक्षर पुनश्च ध्वनि एतयोः सम्बन्ध संस्थाप्य यदा पाठयामः तादृशी पाठनविधि किम् अस्ति? प्रत्यक्षविधि, शाब्दिकविधि, समग्रभाषाविधि, आंशिकभाषाविधि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति शाब्दिकविधि। शाब्दिकविधि इत्युक्ते फोनिक्स् मेथड्। एतत् किम् अस्ति एकवारं स्पष्टतां करोमि। प्रत्यक्षविधि मध्ये किं भवति? शब्दपद मध्ये मेलनं भवति। उदाहरण शब्दयोः मध्ये मेलनं भवति। शाब्दिकविधि इत्युक्ते वर्णेन सह ध्वनि इत्यस्य यथा मेलनम्। एतत् पश्यन्तु चित्रं। यदा वयम् आङ्ग्लजनानां कृते पाठयामः, क इति वदामः, कदाचित् ते क इति वर्णं न जानन्ति, अतः तेषां पुरतः किं स्थापयामः? के ए क एतत् वदन्तु। अतः एतदेव अस्ति अस्माकं फोनिक् मेथड् इति। शब्दानाम् उच्चारणं कथं भवति तदेव भवति मुख्यमेव। शब्द पुनश्च ध्वनि एतयोः मेलनं वा एतयोः मेलनं सम्पादनं कृत्वा यदि पाठयामः चेत् सा विधिः भवति शाब्दिकविधिः। यद् वयम् आङ्ग्लभाषायां वदामः फोनिक् मेथड् इति। अग्रे गच्छामः। द्वितीयप्रश्नः इतः अस्ति। प्रश्नानाम् उद्देश्यं किं नास्ति? प्रश्नं यदा वयं स्थापयामः, प्रश्नानाम् उद्देश्यं किं नास्ति? अध्यापकस्य प्रश्नकौशलस्य विकासः, छात्र अध्यापकयोः सहभागिताः वर्धनं, छात्राणां पूर्वज्ञानस्य परिचयः, छात्राणाम् उद्दीपनं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनविकल्पः भवति प्रथमविकल्पः एव, अध्यापकस्य प्रश्नकौशल्यस्य विकासः। वयं प्रश्नान् पृच्छामः किमर्थं? नाम छात्राणां विकासार्थं, न तु शिक्षकस्य विकासार्थम्। अध्यापकस्य प्रश्नकौशल्यस्य विकासः भवतु, तदर्थं वयं प्रश्नान् न पृच्छामः। अतः समीचीनम् उत्तरम् अत्र भवति प्रथमविकल्पः एव। परवर्ती प्रश्नः अस्ति तृतीयप्रश्नः। अधस्तनेषु अभिजातभाषायाः इत्युक्ते क्लासिकल् लाङ्ग्वेज् किं निष्कर्षं नास्ति? शास्त्रीयभाषा इति अपि अभिजातभाषा इत्युक्ते शास्त्रीयभाषा वा क्लासिकल् लाङ्ग्वेज् इत्यस्य अथवा तदर्थं कः नियमः भवति? अत्र विकल्पेषु कः नियमः नास्ति एव। इत्युक्ते सरलभाषया वदामः चेत् एका शास्त्रीयभाषा अनुमतिं प्राप्तुं के नियमाः भवेत्, किन्तु इतः कः नियमः नास्ति। भाषायाः 1500 वर्षतः 2 वर्ष पुरातनः इतिहासः लिखितसाहित्यं भवेत् वा अस्ति। भाषायाः कानिचन प्राचीनसाहित्यानि महाकाव्यानि सन्ति। भाषा अनुसूचितभाषावर्गे न स्यात्। भाषायाः मौलिकसाहित्यपरम्परा स्यात्। इतरभाषावर्गेभ्यः उद्धृतसाहित्यं न स्वीक्रियात्। किञ्चित् एतस्मिन् विषये स्पष्टतां करोमि, यतोहि क्लासिकल् लाङ्ग्वेज् सम्पर्कात् अस्ति। इदानीं पर्यन्तं यदि पश्यामः चेत् भारते 6 क्लासिकल् इत्युक्ते शास्त्रीयभाषाः सन्ति एव। प्रारम्भिकसमये संस्कृतभाषा भवति, अनन्तरं द्राविडभाषा भवन्ति। द्राविडम् इत्युक्ते तमिळ्, तेलुगु, मलयाळं, पुनश्च अनन्तरं कन्नडः, पुनश्च अस्माकम् उत्कलस्य भाषा कन्नडभाषा। एवं प्रकारेण 6 भाषाः एव क्लासिकल् अथवा शास्त्रीयभाषारूपेण भारते प्रसिद्धाः सन्ति। कदा एतादृश नियमः आगच्छति? नाम 2014 तमवर्षे एव ओडियाभाषा एव अस्माकं क्लासिकल् लाङ्ग्वेज् अन्तर्भुक्ते भवति। ततः पूर्वम् ओडियाभाषा अपि क्लासिकल् लाङ्ग्वेज् रूपेण अपि न आसीत्, शास्त्रीयभाषारूपेण न आसीत् एव। 2006 तमवर्षे एव राज्यसभा मध्ये एव एतादृशः नियमः आगच्छन्ति, येन शास्त्रीयभाषायाः ज्ञानम् अस्माकं भविष्यति। के नियमः इत्युक्ते भाषायाः भाषा न्यूनातिन्यूनं 1500 अथवा 200 पुरातनं भवेत्। प्रथमविषयः एव सा भाषा न्यूनातिन्यूनं 1500 अथवा 200 पुरातनः। 1500 पुरातनम् अस्माकम् ओडियाभाषा भवेत् अस्ति एव। भाषायाः कानिचन प्राचीनसाहित्यानि महाकाव्यानि सन्ति। संस्कृतभाषायां पश्यन्तु बहूनि महाकाव्यानि सन्ति, बहूनि प्राचीनसाहित्यानि सन्ति, अत्र संशयः नास्ति। अन्तिमविकल्पं पश्यन्तु, भाषायाः मौलिकसाहित्यपरम्परा इतरभाषावर्गेभ्यः उद्धृतसाहित्यं न स्वीकुर्यात्। यथा अन्यभारतीयभाषां पश्यति, संस्कृतं पश्यामः चेत् संस्कृतात् अन्यभाषीयः ग्रन्थाः सन्ति, यथा रामायणं, महाभारतम् अन्यभाषाद्वारा अनुवादं भवति।
भवति, किन्तु अन्यभाषातः संस्कृतभाषां प्रति किमपि प्राचीनसाहित्यम् अनुदितं नास्ति। अतः संस्कृतमपि एका प्राचीनभाषा अथवा शास्त्रीयभाषा इति उल्लिखिता अस्ति। अस्तु, किन्तु एतेषु विकल्पेषु भिन्नविकल्पः भवति। अयं विकल्पः तृतीयविकल्पः भाषा अनुसूचितभाषावर्गे न स्यात्। एषः विकल्पः अत्र समीचीनः भवति एव। परवर्ती प्रश्नं पश्यामः। लेखनकौशलस्य उद्देश्यम् अस्ति। वयं लेखनकौशलस्य विकासं किमर्थं कुर्मः? पत्रलेखनाय, गीतश्रवणेन, सूत्रकण्ठस्थीकरणेन, शुद्ध उच्चारणेन। समीचीनं विकल्पं पश्यामः चेत् अत्र समीचीनः विकल्पः भवति पत्रलेखनाय। लेखनकौशलस्य विकासस्य उल्लेखम् अस्ति पत्रलेखनाय। परवर्ती प्रश्नं पश्यामः। विद्यार्थीनां श्रवणकौशलस्य आकलनं कर्तुं शक्यते। छात्राः कियत् श्रुतवन्तः तस्य आकलनं कर्तुं वयं किं कर्तुं पारयामः? एवं प्रकारेण प्रश्नः अस्ति एव। प्रतिदिनं पुनः पुनः अभ्यासद्वारा वारं छात्रान् अभ्यासं कारयामः, तेन छात्राणां श्रवणकौशलस्य आकलनं कर्तुं शक्नुमः। अथवा कथायाः वर्णनं कृत्वा तदुपरि बौद्धपरकप्रश्नैः प्रारम्भिकसमये एकां कथां वदामः, यापि पञ्चतन्त्रता भवतु अथवा इतरकथा भवतु, कथां वदामः, तदुपरि प्रश्नान् पृच्छामः, तेन कर्तुं शक्नुमः। अधिकमौनवाचनार्थम् अवसरप्रदानेन अधिकाधिक भवन्तः मौनवाचनं कुर्वन्तु तथैव उक्त्वा, अथवा छात्राणां भ्रमणार्थं बहिः नीत्वा, अथवा छात्रान् भ्रमणाय कुत्रचित् बहिः नयामः चेत् पश्यामः चेत् अत्र तृतीयचतुर्थविकल्पः कदापि शुद्धं न भवति। अभ्यासः अपि वारं अभ्यासः अपि शुद्धं न भवति, सम्यक् उत्तरं भवति द्वितीयविकल्पः। कथायाः वर्णनं कुर्मः, अनन्तरं प्रश्नान् पृच्छामः, येन वयं ज्ञातुं पारयामः तस्य श्रवणकौशलं कियत् सम्यक् आसीत्। परवर्ती प्रश्नं पश्यन्तु। षष्ठप्रश्नः अस्ति। बलाघातम् इति कदा प्रयुक्तः दृश्यते? नाम कथनकाले अथवा कथनकाले एव भवति, भाषणकाले एव बलाघातः भवति। वदामः कुत्रचित् विरामचिह्नः भवति, सामान्यरूपेण क्षणं भवामः। बलाघातम् इति कदा प्रयुक्तः भवति? गहनपठने, मौखिक अभिव्यक्त्यां, लिखित अभिव्यक्त्यां, मौनपठने। पठनं मौनपठनम् एतद्द्वयं तु न भवति। अस्मिन् काले तु वयं बलाघातं न कुर्मः, वयम् आनन्देन एव पठामः, अतः एतद् विकल्पद्वयमेव अशुद्धं भवति। लिखित अभिव्यक्ति समये अपि वयं वाचनं न कुर्मः, मुख उद्घाटनं न भवति, अतः अत्रापि शुद्धम् उत्तरं न भवति। सम्यक् उत्तरं मौखिक अभिव्यक्ति काले। सप्तमः प्रश्नः अस्ति। पठनस्य प्रारम्भिकस्थितिः शिक्षकः ध्यानं दद्यात् इति भवत्येव। पठनस्य प्रारम्भिककाले शिक्षकः कुत्र ध्यानं दद्यात् वा दातव्यः? भाषायाः वर्णमालायाः कण्ठस्थीकरणे, पठनस्य प्रवाहे, अक्षरध्वनिस्वमन्वये, अथवा पठनस्य शुद्धतायां। सामान्य प्रश्नः अस्ति एव। पठनस्य प्रारम्भिकसमये शिक्षकः कुत्र ध्यानम् अधिकाधिकं दद्यात्? सम्यक् विकल्पं पश्यामः चेत् तृतीयविकल्पः एव भवति, अक्षरध्वनिसमन्वये। यतोहि कण्ठस्थीकरणं कदापि मुख्यं लक्ष्यं नास्ति भाषाशिक्षणे। प्रारम्भिकस्थितिः अस्ति, अतः पठने प्रवाहः कदापि न समागमिष्यति, शुद्धता अपि न आगमिष्यति। अतः अक्षरध्वनि यथा सः अक्षर अस्ति तथा सः उच्चारणं करोति अथवा न करोति, तत्र एव शिक्षकस्य सर्वदा ध्यानं भवेत् एव। अतः समुचितो विकल्पः अत्र भवति अक्षरध्वनिसमन्वये इति। परवर्ती प्रश्नं प्रति गच्छामः। बहूनां प्रश्नः अपि अस्ति, प्राक्टिस् सेट् 3 इत्यस्य किमर्थं न आगच्छति? तत्र काचित् समस्या आसीत् एव, अतः न आगच्छति। शीघ्रं तस्यापि उत्तरपुस्तिकाम् अपि भवन्तः प्राप्स्यन्ति एव। परवर्ती अष्टमः प्रश्नः अस्ति। व्याकरणपर्यायो अस्ति, व्याकरण इत्यस्य पर्यायवाची शब्दं किम् अस्ति इति प्रश्नं करोति। मानवानुशासनं, शब्दानुशासनं, राष्ट्रानुशासनं, सैनिकानुशासनं। समुचितविकल्पं पश्यामः चेत् व्याकरणं नाम शब्दानुशासनं। परवर्ती प्रश्नं पश्यन्तु। नवमः प्रश्नः अस्ति। श्रवणं पठनं चैव ग्रहणात्मककौशलम्, अभिव्यक्त्यात्मककौशलं, रुच्युत्पादककौशलं, कौशलं केवलं। श्रवणं पठनं भवति अस्माकं ग्रहणं कुर्मः, श्रुत्वा अथवा पठित्वा वयं विषयान् ग्रहणं कुर्मः, अतः समुचितविकल्पः अत्र भवति ग्रहणात्मककौशलम्। अभिव्यक्तिकौशल इत्युक्ते के भवति? नाम अभिव्यक्तिकौशलमध्ये आगच्छति लेखनं पुनश्च भाषणं। दशमः प्रश्नः अस्ति। नवीनशिक्षणपद्धत्यां व्याकरणशिक्षणस्य सर्वाधिक रुचिकरो विधि मन्यते। जानीमः वयमेव नवीनशिक्षणपद्धतिद्वारा किं भवति? व्याकरणशिक्षादाननिमित्तं सर्व उत्तमा पद्धतिः का वर्तते?
पारायण अस्ति, सूत्रकण्ठस्थीकरणम्, आगमन निगमन अर्थबोधनम्। समुचितविकल्पं पश्यामः चेत् तत्र सम्यक् विकल्पः भवति तृतीय विकल्पः आगमन निगमन विधि। आगमन निगमन इत्युक्ते आरोह अवरोह पद्धति। अखिल भारतीय स्तरे आगमन निगमन इति पद्धति एव प्रचलति, अतः अत्रापि आगमन निगमन इति उल्लिखितः अस्ति। अन्यथा सम्यक् एव आरोह अवरोह पद्धति। इदानीं विद्यालयेषु अपि आरोह अथवा अवरोह पद्धतिद्वारा एव शिक्षादानं प्रचलति, व्याकरणशिक्षादानम्। आरोह अवरोह पद्धति सम्पर्के अपि अहं वीडियो निर्मितवान्, उपरि ऐ बटन् मध्ये अस्ति एव, गत्वा तद् वीडियो अपि भवन्तः द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति, युवलेखकानाम् आवश्यकता अनुसारं शिक्षकाः प्रतिक्रियां कुर्यात्। ये युवलेखकाः सन्ति, ये चिन्तयन्तु बालाः सन्ति, ते किमपि किमपि रचनां कुर्वन्ति। तादृशानां नाम युवलेखकानाम् आवश्यकता अनुसारं शिक्षकस्य प्रतिक्रिया कीदृशी भवेत् इत्युक्ते तेषां कृते तैः साकं कथं व्यवहारः करणीयः इति भवति, तेषां कृते पुरस्काररूपेण किं दातव्यं, मूल्याङ्कनम् इति वक्तुं शक्नुमः एव। तैः कृतानां व्याकरणगतत्रुटीनां विस्तृतप्रतिपुष्टि दत्वा तैः सम्यक् कार्यं कृतम् इति प्रशंसां कृत्वा तेषां कृतिभ्यः उद्धारणं कृत्वा विशिष्टं टिप्पणीं च दत्वा त्रुटीनाम् उपेक्षां कृत्वा निर्दिश्य कक्षायां तेषाम् उत्तमलेखनार्थं सन्माननं कृत्वा। पश्यामः चेत् अत्र प्रथमविकल्पः अशुद्धमेव भवति, यतोहि व्याकरणगतत्रुटीनां प्रारम्भिकसमये न द्रष्टव्य एव। तदुपरान्तः अस्ति पुनश्च तैः सम्यक् कार्यं कृतम् इति प्रशंसां कुर्मः। समानरूपेण अपि प्रशंसाविषये चतुर्थविकल्पे लिखितम् अस्ति, अतः द्वितीय अथवा चतुर्थ भवति। इतोपि तत्र किम् उल्लिखितः अस्ति, उदाहरणं कृत्वा कक्षायां तेषां विषये वदामः, पुनश्च विशिष्टटिप्पणीं च दद्मः। इत्युक्ते प्रारम्भिकसमये तेषां प्रशंसां कुर्मः, परवर्तिकाले यदि कुत्रचित् अशुद्धताम् अस्ति तर्हि तस्य मूल्याङ्कनं कृत्वा अपि सूचनीयम्। अतः चतुर्थ अपि न भवति, यतोहि द्वितीय एव उभयबिन्दुः समानरूपेण अस्ति, अतः द्वितीयविकल्पे एव अत्र समीचीनं भवति। त्रुटीनाम् उपेक्षां कर्तुं निर्दिश्य, त्रुटीनां विषये कदापि न वक्तव्यः एव। परवर्ती प्रश्नः अस्ति, भाषायाः कौशलानि सन्ति। कति भाषाकौशलानि सन्ति इति प्रश्नं करोति। संशयः नास्ति एव, अत्र 4 भाषाकौशलानि सन्ति। परवर्ती प्रश्नः अस्ति, अधस्तनेषु भाषा अधिग्रहण अधिगमयोः मूलभूतं पार्थक्यं वर्तते। इत्युक्ते अधो ये लिखितानि सन्ति तेषु भाषा अधिग्रहण पुनश्च अधिगम एतयोः मध्ये मूलभूतपार्थक्यं वर्तते। इत्युक्ते अधिगम पुनश्च अधिग्रहण इत्युक्ते भाषाग्रहण पुनश्च भाषा अवबोधन मध्ये कः पार्थक्यः। समुचितविकल्पं पश्यामः चेत् अत्र उत्तमविकल्पः भवति भाषायाः सामुख्यं। समुचितविकल्पः अत्र भवति भाषायाः सामुख्यम् इति। परवर्ती प्रश्नः अस्ति 14 प्रश्नः, संयोजनकशब्दानाम् अधिकं प्रयोगः भवति। संयोजनकशब्दानाम् अधिकः प्रयोगः कुत्र भवति इति प्रश्नं करोति। प्रश्नकौशले, श्यामपट्टकौशले, प्रस्तावनाकौशले, व्याख्याकौशले। संयोजनकशब्द इत्युक्ते भवन्तः अवगच्छन्ति इति चिन्तयामि। संयोजनक इत्युक्ते भवति समुच्चारितशब्दः। समुच्चारित इति न वदामः, पर्यायवाची शब्दः इति वक्तुं शक्नुमः एव। पर्यायवाची समुच्चारित भिन्न भिन्न इति भवति एव। पर्यायवाची शब्दानां प्रयोगः कस्मिन् काले कुर्मः एव। प्रश्नकौशले तु नास्ति एव, श्यामपट्टकौशले न भवति, प्रस्तावनासमये अपि न कुर्मः। कुत्र कुर्मः इत्युक्ते व्याख्यानसमये। यदा व्याख्यां कुर्मः तस्मिन् काले एव अधिकाधिकः पर्यायवाची शब्दानां वयं प्रयोगं कुर्मः एव। परवर्ती प्रश्नः अस्ति 15 प्रश्नः अस्ति, मातृभाषायाः संसाधनरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्ति न समीचीना। प्रश्नम् अवगच्छन्तु, न समीचीना इति वदति। मातृभाषायाः संसाधनरूपेण, मातृभाषाम् एकम् उपकरणरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्ति न समीचीना। मातृभाषां वयम् एकं किं कुर्मः, प्रयोगं कुर्मः, उपकरणरूपेण प्रयोगं कुर्मः, छात्राणाम् अवबोधनाय प्रयोगं कुर्मः। अतः एतेषु का उक्ति समीचीना नास्ति। एषा बालानाम् अधिगमे चिन्तने सम्प्रेषणे च साहाय्यं करोति, सम्यक् एव भवति। छात्राणाम् अधिगमने अपि सहायतां करोति। तेषाम् अर्थबोधप्रक्रियायां मातृभाषा गुणात्मकं भूमिकां निर्वहति। इत्युक्ते छात्राणाम् अर्थावबोधने अपि मातृभाषा सम्यक् स्थानं स्वीकरोति, एतदपि सम्यक् अस्ति। शिक्षणविधीनां विस्तारार्थं मातृभाषा साहाय्यं करोति।
विधीनां विषये इत्युक्ते प्रश्नं भवतु अथवा यत्किमपि अस्माकं विधयः वर्तन्ते, प्रश्नोत्तरविधिः भवतु अथवा व्याख्यानविधिः भवतु, काठिन्यनिवारणसमये एतेषु सर्वेषु स्थानेषु मातृभाषा सहायतां करोति, एतदपि सम्यक् अस्ति। द्वितीयभाषायाः उपेक्षां कर्तुं मातृभाषा साहाय्यं करोति, एषा उक्तिः सम्यक् नास्ति। यतोहि द्वितीयभाषा अस्ति इत्युक्ते अन्या एका भाषा अस्ति। यथा चिन्तयन्तु ओडिशा सर्वकारीयविद्यालयेषु यदि इङ्ग्राजीभाषां पाठयामः, तत्र तु इङ्ग्राजीभाषाद्वारा न पाठयामः, तत्र मातृभाषया प्रयोगं भवति। अतः द्वितीयभाषां कदापि उपेक्षां न करोति एव मातृभाषा। अतः समीचीनविकल्पः अत्र अस्ति एव, चतुर्थविकल्पः एव। परवर्ती प्रश्नं पश्यन्तु। आदर्शवाचनस्य प्रयोजनम् अस्ति। आदर्शवाचनं जानीमः एव, शिक्षणस्य प्राक् एव भवति। इत्युक्ते प्रारम्भिकसमये प्रश्नावना अनन्तरं शिक्षकः आदर्शवाचनं करोति। आदर्शवाचनस्य प्रयोजनम् अस्ति। आदर्शवाचनं किमर्थं वयं कुर्मः? श्रुतलेखनाय, उच्चारणशिक्षणार्थं, त्रुटिसंशोधनार्थं, काठिन्यनिवारणाय। यद् हर्वटीयपञ्चपद्धतिः भवति तेषु एव एषः विकल्पः सम्यक् अस्ति, तत्रैव एषः विकल्पः आगच्छति। अतः आदर्शवाचनस्य प्रयोजनं किमर्थम् अस्ति इति प्रश्नं करोति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। आदर्शवाचनस्य आवश्यकता भवति उच्चारणशिक्षणाय। प्रारम्भिकसमये आदर्शवाचनस्य लक्ष्यं किमस्ति? शिक्षकः उचितविरामचिह्नानां प्रयोगं कृत्वा विषयं पठति, तदनुगुणं छात्राः अपि तथैव पठिष्यन्ति, अग्रे अनुवाचनं करिष्यन्ति, तदर्थम् आदर्शवाचनं चलति। अतः आदर्शवाचनस्य आवश्यकता अस्ति उच्चारणशिक्षणनिमित्तमेव। परवर्ती प्रश्नः अस्ति, माध्यमिकस्तरे बालस्य भाषाविकासार्थं सर्वतो महत्त्वपूर्णम् अस्ति। प्रारम्भिकसमये छात्राणां भाषाविकासार्थम् अत्यधिकं महत्त्वपूर्णं किम् अस्ति? व्याकरणस्य ज्ञानं, भाषासमृद्धवातावरणं, भाषायाः पाठ्यपुस्तकं, बालस्य आकलनम्। इत्युक्ते छात्रस्य भाषाविकासार्थं सर्वाधिकं महत्त्वपूर्णं किम् अस्ति इति प्रश्नं करोति। प्रारम्भिकसमये व्याकरणस्य ज्ञानं तु न आवश्यकमेव। व्याकरणज्ञानेन एव छात्रः भाषाधिगमः कदापि न भविष्यति। व्याकरणज्ञानेन विना एव सः प्रारम्भिकसमये भाषा अधिग्रहणं करोति। यदि प्रारम्भिकसमये व्याकरणं यदि पाठयामः चेत् भाषाग्रहणं कदापि न भविष्यति, सदा कन्फ्यूस् भविष्यति। प्राथमिकस्तरे भाषाविकासार्थम् इतोपि किम् आवश्यकं? पाठ्यपुस्तकानि, एतदपि न आवश्यकं। बालस्य आकलनमपि न करणीयं। प्रारम्भिकसमये किम् आवश्यकं? भाषासमृद्धवातावरणं। यदि वयं छात्रं, यदि लघुबालः अस्ति, यथा अहं दृष्टवान् एव अस्माकम् उत्कले द्वौ परिवारौ स्तः, यत्र लघुशिशवः सन्ति, तेषां मातृभाषा संस्कृतं भवेत्, तदर्थं ते प्रयासं कुर्वन्ति। उभयमातरौ किं कुर्वन्ति? सर्वदा शिशुः पुरस्तात् एव संस्कृतेन वार्तालापं कुर्वन्ति। अतः कथनस्य अभिप्रायः, अनेन छात्रस्य किं भवति? अनेन बालस्य संस्कृतभाषा विकासः भवति, सः सम्प्रति संस्कृतभाषा वातावरणे तिष्ठति। अतः प्राथमिकस्तरे बालस्य भाषाविकासार्थं सर्वाधिकं महत्त्वपूर्णं भवति भाषासमृद्धवातावरणं। यदि भाषासमृद्धवातावरणम् अस्ति चेत् सः तस्यां भाषायां नाम मूर्धन्यस्थानं प्राप्तुम् अर्हति एव। अस्माकं मातृभाषा दक्ष्या अस्ति, ओडियाभाषया वयं दक्ष्या। किमर्थम्? अस्माकं बाल्यजीवनं मातृभाषीयपरिवेशे एव आसीत् एव। अतः इदानीम् अस्माकं मातृभाषाज्ञानं दक्षतापूर्णम् अस्ति। परवर्ती प्रश्नं पश्यन्तु। निम्नलिखितेषु पठनशिक्षणस्य विधिः का नास्ति? पठनशिक्षणाय का विधिः न चलति? चित्रविधिः, वर्णोच्चारणविधिः, अनुकरणविधिः, प्रश्नोत्तरविधिः। पश्यामः चेत् पठनशिक्षणाय वर्णोच्चारणस्य ज्ञानम् आवश्यकं। तत्र वर्णोच्चारणं प्रारम्भिकसमये एव आगच्छति। परवर्ती विकल्पः अस्ति अनुकरणं कृत्वा अपि तत्र चलति। पुनश्च अस्ति प्रश्नोत्तरविधिः, एषा विधिः अपि चलति। अतः सम्यक् उत्तरम् अत्र भवति चित्रविधिः एव अस्माकं पठनकौशले आवश्यकं न भवति। अत्र सम्यक् विकल्पः भवति चित्रविधिः। पत्रदानम् इत्युक्ते पत्राधानं पोर्ट्फोलियो एकम् उदाहरणम् अस्ति। पोर्ट्फोलियो कस्य उदाहरणम् अस्ति? स्वतः आकलनं, छात्रः स्वस्य आकलनं करोति यदि तत् पोर्ट्फोलियो भवति। शिक्षकाकलनं, शिक्षकमूल्याङ्कनं करोति चेत् तत् पोर्ट्फोलियो अस्ति। अथवा उभय स्वतः आकलनस्य, शिक्षक आकलनस्य, अथवा राज्य बोर्ड द्वारा आकलनस्य। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति पोर्ट्फोलियो इत्युक्ते भवति स्वतः आकलनं पुनश्च शिक्षकस्य आकलनं। शिक्षकः किं करोति? कक्षां प्रति आगच्छति, 10 निमेषात्मकपरीक्षा, श्रेणीपरीक्षा अस्ति, 10 प्रश्नान् शिक्षकः वदति, अनन्तरं तस्य मूल्याङ्कनं, छात्र उत्तराणि लिखन्ति। तदुपरान्तं सः छात्रैः
नाम छात्रद्वारा एव संशोधनं करोति। अनन्तरं छात्रः स्वयं जानाति सः कुत्र कुत्र शुद्धतां कृतवान्। यदि इच्छति चेत् शिक्षकः अपि खातिकाः सङ्गृह्य खातिकाः अपि संशोधनं कर्तुम् अर्हति। अतः वक्तुं शक्नुमः पोर्ट्फोलियो इत्युक्ते उदाहरणं भवति उभयस्वतः आकलनस्य शिक्षक आकलनस्य इति। लिखित अभिव्यक्ति कस्मिन् भवति अथवा लिखित अभिव्यक्ति कुत्र प्रचलति? पत्रलेखने कस्मिन् न भवति, क्षम्यतां, लिखित अभिव्यक्ति कुत्र न प्रचलति? पत्रलेखने, निबन्धलेखने, वादविवादे, जीवनीलेखने। लिखित्वा स्वस्य चिन्तनं कुत्र वयं प्रकाशनं कुर्मः? पत्रं विलिख्य अस्माकं मनसि किं किं चलति एतत् सर्वं वयं प्रकाशनं कुर्मः। अत्र पत्रलेखनं सम्यक् अस्ति, निबन्धलेखनमपि सम्यक् अस्ति, किन्तु वादविवादः अत्र समुचितविकल्पः नास्ति एव। अतः सम्यक् उत्तरम् अत्र भवति वादविवादे। विवादे तर्कं चलति एव, एषः एकः विषयः उक्तवान्, अनन्तरं सः अन्यम् एकं विषयं भवति। तत्र अस्माकं चिन्तनस्य मौखिक अभिव्यक्तिः भवति, न तु लिखित अभिव्यक्ति। वादविवादेपि कार्यं लिखितरूपेण चलति, कार्यं अभिव्यक्ति भवति, किन्तु लिखितरूपेण न भवति। परवर्ती प्रश्नं पश्यन्तु, 22 प्रश्नः अस्ति एव। पद्यशिक्षणस्य प्रमुखः अर्थः अस्ति। पद्यशिक्षणस्य प्रमुख अर्थं किम् अस्ति? भावबोधः, शब्दार्थबोधः, सरलार्थबोधः, पठनबोधः इति। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। पद्यशिक्षणस्य प्रमुख अर्थः किम् अस्ति? प्रमुखं लक्ष्यं किम् अस्ति? अत्र सम्यक् विकल्पः भवति भावबोधः इति। पद्यशिक्षणस्य मुख्यं लक्ष्यम् अस्माकं भवति रसानुभूति अथवा भावानुभूति। पद्यस्य भावः किम् अस्ति तदेव अस्माकं ज्ञानं भवेत्। अतः पद्यशिक्षणस्य प्रमुखं लक्ष्यम् अथवा प्रमुख अर्थः भवति भाव अवबोध इति अथवा रसानुभूतिप्राप्ति इति। अग्रे पश्यामः, परवर्ती प्रश्नं पश्यन्तु। 23तमः प्रश्नः अस्ति एव। सम्भाषणकौशलस्य गतिविधेः आकलनसमये अधोलिखितेषु किं न आवश्यकं? यदि सम्भाषणं पाठयामः, सम्भाषणकौशलस्य यदि वर्धनं कुर्मः, सम्भाषणकौशलस्य गतिविधिसमये वा गतिविधेः आकलनसमये अधोलिखितेषु किं न आवश्यकम्? एतेषु किं न द्रष्टव्यं? ध्वनीनां शब्दानाम् उच्चारणं सम्यक् रूपेण भवति अथवा न भवति, एतत् द्रष्टव्यमेव, अन्यथा तु तत्र अशुद्धं भवति। सन्दर्भे आगतानां शब्दानाम् उचितरूपाणां प्रयोगः। ये शब्दानां यादृशानां शब्दानां प्रयोगः भवति, यासां शब्दानां प्रयोगं भवति, तासां शब्दानाम् उचितरूपाणां प्रयोगः भवति अथवा न भवति। यथा कश्चन संस्कृतेन वदति अहं गच्छति इति वदति चेत् तत् शुद्धं वा नास्ति, तस्मिन् काले तदपि द्रष्टव्यम्। अहं गच्छामि इति वक्तव्यम् इत्यपि तेषां तस्य कृते कदाचित् सूचनीयं। ध्वनिशब्दयोः नाम सम्यक् रूपेण व्यवहारः तदपि द्रष्टव्यमेव। तृतीयः अस्ति शब्दकोशस्य उपयोगः। सः सम्भाषणकाले शब्दकोशस्य व्यवहारं करोति वा? न, सम्भाषणकाले कदापि शब्दकोशस्य व्यवहारः न करणीयः। अतः तृतीयविकल्पः एव अत्र समीचीनः भवति। अतः वक्तुं शक्नुमः एव, अत्र सम्यक् उत्तरं भवति तृतीयविकल्पः, शब्दकोशस्य प्रयोगः इति। भाषणे स्पष्टता अस्ति अथवा नास्ति एतदपि द्रष्टव्यम्। अत्र सम्यक् विकल्पः भवति शब्दकोशस्य उपयोगः। सम्भाषणकाले अथवा सम्भाषणकौशलस्य गतिविधिः यदि आकलनं कुर्मः तस्मिन् काले शब्दकोशस्य उपयोगः यथा स न कुर्यात् तत्र अस्माकं ध्यानं भवेत्। परवर्ती प्रश्नः अस्ति, किं शिक्षणसूत्रम् अशुद्धम्? एतेषु किं शिक्षणसूत्रम् अशुद्धम् अस्ति? सामान्यात् विशिष्टं प्रति, तर्कात् अनुभवं प्रति, अंशात् पूर्णं प्रति, ज्ञानात् अज्ञानं प्रति। ज्ञातात् अज्ञातं प्रति शिक्षणसूत्राणि सन्ति। एकवारं प्रत्येकस्मिन् विषये एव स्पष्टतां किञ्चित् करोमि एव। सामान्यात् विशिष्टं प्रति, सामान्यं किं भवति? सामान्यं नियमः भवति। पुस्तकीयः विषयः भवति तत् सामान्यं भवति, तं विषयं कः अपि पाठयितुं शक्नोति, कः अपि पठितुं शक्नोति, किन्तु तस्य अवबोधनमेव किं भवति? विशिष्टं भवति। अतः सामान्यं विशिष्टं प्रति शुद्धमेकमेव वर्तते। अशुद्धम् इति पृच्छति। तर्कात् अनुभवं प्रति, तर्कं भवति एव किन्तु अनुभवं सर्वे वक्तुं न पारयन्ति। अनुभवकथनद्वारा किं भवति? छात्राणां मौलिकविकासः भवति, बौद्धिकविकासः भवति। अतः तर्कात् अनुभवं प्रति एतदपि सम्यक् अस्ति। अंशात् पूर्णं प्रति, पुस्तके पूर्णविषयः भवति, अंशं प्रति नेतव्यः। इत्युक्ते हस्तविषये पाठयामः, हस्तः एषः हस्तः इति कः वक्तुं शक्नोति, किन्तु हस्तस्य प्रत्येकम् अंशं कः दृष्ट्वा यदि पाठयति चेत् एकमेकम् अंशं यदि वयं पाठयामः चेत् किं भवति? सम्यक् भवति। अतः अंशात् पूर्णं न भवति। यथा वयं पाठयामः शरीर अङ्गानां विषये, प्रारम्भिकसमये वदामः मनुष्यशरीरः,
तदुपरान्त वदामः यत् मस्तिष्कः, चक्षुः, पुनश्च नासिका, कर्णः एतद् वदामः, न तु साक्षात् अन्ते प्रविशामः। अन्तकोशः एवं तु न वदामः एव। पाकस्थली एतत् किमस्ति, अंशः अस्ति शरीरस्य, उदरस्य अंशः अस्ति। अतः प्रारम्भिकसमये उदरविषये पाठनीयं शरीराङ्गपाठनसमये, अनन्तरं पाकस्थलीविषये वक्तव्यमेव। अतः अत्र सम्यक् विकल्पः भवति अंशात् पूर्णं प्रति। शुद्धम् अत्र किं भवेत्, पूर्णतः अंशं प्रति। अवगच्छन्ति इति चिन्तयामि। यथा जम्मूप्रदेशविषये पाठनीयम् इत्युक्ते तत्र जम्मूप्रदेशस्य प्रसिद्धं स्थानम् एकमस्ति शिवखुडि इति, अधिकाधिकजनाः न जानन्ति। अतः प्रारम्भिकसमये किं भवत् नाम, तत्र जम्मूप्रदेशे इति वक्तव्यम्, अनन्तरं अन्यप्रसिद्धानि स्थानानां विषये वक्तव्यमेव। अस्तु, अग्रे गच्छामः। 26तमः प्रश्नः अस्ति, वस्तुनिष्ठपरीक्षायाः विशेषता अस्ति। वस्तुनिष्ठ इति जानन्ति, परीक्षणं द्विविधं भवति। एकमस्ति निबन्धात्मकपरीक्षा, परीक्षणं नास्ति परीक्षा। परीक्षा द्विविधा भवति, एका अस्ति निबन्धात्मकपरीक्षा, अन्य एका अस्ति वस्तुनिष्ठात्मकपरीक्षा। वस्तुनिष्ठपरीक्षायाः विशेषता का अस्ति? वस्तुनिष्ठपरीक्षा वैधतात्मका भवति, अर्थात् लाङ्ग् टैम् चलति, सम्यक् अस्ति। वस्तुनिष्ठता भवति, एतदपि सम्यक् अस्ति। विश्वसनीया भवति, एतदपि सम्यक् अस्ति। एताः सर्वाः विशेषताः सन्ति, एतदपि सम्यक् भवति। अतः सम्यक् विकल्पः अत्र चतुर्थ एव भवति एव। अतः एव OSSTT, CBT, CHT एताः परीक्षाः एव वस्तुनिष्ठयुक्ताः भवन्ति एव। परवर्ती प्रश्नः अस्ति, पाठ्यपुस्तकात् बहिर्गमनं, गोयिङ्ग् टु बियोण्ड् टेक्स्ट् बुक् इत्युक्ते किम्? पाठ्यपुस्तकपूरकपाठनसामग्रीणां सम्बन्धनं, पाठ्यपुस्तकस्य उपेक्षां कृत्वा ततः बहिर्गमनं, पाठ्यपुस्तककेन्द्रितज्ञानं स्यात्, पाठ्यपुस्तकात् बहिर्गमनं कृत्वा छात्राणां भारम् अधिकं वर्धनम्। अन्तिमविकल्पः तु न भवति एव, अन्तिमविकल्पः सम्पूर्णरूपेण अशुद्धम् अस्ति। पाठ्यपुस्तककेन्द्रितज्ञानं स्यात् एतदपि नास्ति, यदि छात्रकेन्द्रितः भवेत्, न तु पाठ्यपुस्तककेन्द्रितः। पाठ्यपुस्तकस्य उपेक्षां कृत्वा ततः बहिर्गमनम् एतदपि नास्ति, अतः समीचीनविकल्पः अत्र भवति पाठ्यपुस्तकस्य पूरकपाठनसामग्रीणां प्रबन्धनं। पाठ्यपुस्तकात् बहिर्गमनम् इत्युक्ते पाठे विषये अस्ति शरीर अङ्गानां परिचयः। तस्मिन् स्थाने वयं छात्रान् किं कुर्मः, साक्षात् एकस्य शरीरस्य अङ्गानाम् एकमेकं चित्रं स्थापयामः। इत्युक्ते एतत् सामान्यपाठ्यपुस्तकात् किञ्चित् बहिर्गच्छति एव। परवर्ती प्रश्नः अस्ति, भाषाकौशलस्य विधिः अस्ति। एतेषु भाषाकौशलस्य का विधिः अस्ति? भाषाप्रयोगशाला, सामूहिक अभ्यासविधि, अनुकरणविधि, एते सर्वे विधयः इति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति चतुर्थविकल्पः एव। एते सर्वे एव विधयः, एताः सर्वाः विधयः एव सम्यक् भवन्ति। परवर्ती प्रश्नः अस्ति 29तमः प्रश्नः, शिक्षकः तृतीयकक्षायाः विद्यार्थिनम् एकम् अतिरिच्यम् आवरकं निर्मातुं निर्देशं ददाति। अतिरिक्त आवरकम् इत्युक्ते एन्वलप् इति वक्तुं शक्नुमः एव। विद्यार्थी निर्देशस्य पालनं करोति। भाषाकक्षायाम् एवं विधः गतिविधयः साहाय्यं करिष्यति। एका शिक्षिका किं करोति, एकस्य एन्वलप् निर्मातुं ददाति। एतादृशी चिन्तनं कुत्र प्रचलति वा कस्य कौशलस्य विकासं करिष्यति? तत्र सम्यक् उत्तरः भवति श्रवणकौशलस्य विकासः। छात्राः कीदृशम् एन्वलप् निर्माणं कुर्वन्ति, एतत् सर्वं तस्मिन् क्षेत्रे एव समागच्छति। परवर्ती प्रश्नः अस्ति, संस्कृतशिक्षणे प्रत्यक्षरीतेः प्रयोगः कः प्रारम्भं कृतवान्? प्रत्यक्षपद्धतिं जानीमः एव। प्रत्यक्षपद्धत्याः प्रारम्भः प्रारम्भिकसमये कः करोति एव? डॉक्टर स्वीट् महोदयेन, वेस्ट महोदयेन, प्रोफेसर मेक डाइबोलो महोदयेन, प्रोफेसर BP वकील महोदयेन। पश्यामः चेत् अत्र समुचितविकल्पः भवति चतुर्थविकल्पः एव। प्रोफेसर वकील महोदय एव, BP वकील महोदय एव एतस्य प्रारम्भिकसमये प्रारम्भं करोति एव। मित्राणि, एतदेव अद्यतन अभ्याससत्रस्य केचन प्रश्नाः आसन्। एवं रीत्या प्रत्यहं वयं प्रयासं करोमि, अहमपि प्रत्यहं अभ्यासपत्राणि सत्राणि आनयामि, तत्र वयम् अधिकाधिकचर्चां कुर्मः इति। मिलामः मित्राणि अग्रिमसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।